व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अमलानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्धनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति मुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवा छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृत शौर्यम् इति मुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। अद्य पूर्वं जातु यदोर्लिङ् इति सूत्रस्य व्याख्यानम् अनन्तरं यथासेवम् अन्येषामपि सूत्राणां व्याख्यानं भवति। अत्र जातु यदोर्लिङ् इति सूत्रविषये काशिकाकारः प्रतिपादयति यत् अनवक्लिप्त्यमर्षयोः अर्थयोः जातु यदा इत्येतयोः उपपदयोः अत्र धातोः लिङ् लकारः भवति। तात्पर्यं किं भवति अत्र अनवक्लिप्त्यमर्षयो रकिंवृत्तेऽपि इति सूत्रात् अनवक्लिप्त्यमर्षयोः इत्यस्य अनुवृत्तिर्भवति तस्मिन् सूत्रे। तेन जातु यदा इत्येतयोः उपपदयोः अनवक्लिप्त्यमर्षयोः गम्यमानयोः धातोः लिङ् लकारस्य विधानं भवति, लिङ् प्रत्ययः भवति इत्यपि वक्तुं शक्यते। एतत् सूत्रं लिटः अपवादः वर्तते। यतो हि एतस्मात् पूर्वं यत् सूत्रं वर्तते तत् किङ्किलात्यर्थेषु लिट् इति सूत्रम्। तस्मात् लिट् लकारस्य तेन सूत्रेण लिट् लकारस्य विधानं भवति, तस्य अनुवृत्तिरत्र न भवति। अनवक्लिप्त्यमर्थयो रकिंवृत्तेऽपि इति सूत्रेण लिङ् लकारस्य लिट् लकारस्य उभयोः विधानं भवति। एतत् सूत्रं केवलं लिङ् लकारस्य विधानं करोति। यथा उदाहरणम् अत्र वर्तते काशिका ग्रन्थे, जातु तत्र भवान् वृषलं याजयेत्। अत्र अनवक्लिप्ति इत्यर्थे अयं प्रयोगः वर्तते। यावन्नाम भवान् वृषलं याजयेत् न श्रद्धते न मर्शयामि। अत्र अमर्षस्य अर्थस्य गम्यमाने अत्र अयम् अर्थे गम्यमाने अत्र एवं प्रयोगः वर्तते। जातु यदोर्लिङ् विधाने यदाद्योरुपसंख्यानम् इति वार्तिकमपि अत्र काशिकाकारेण व्याख्यातम्। यदा भवद्विधा क्षत्रियं याजयेत्, यदि भवद्विधा क्षत्रियं याजयेत् न श्रद्धते न मर्शयामि क्रियातिपत्तौ भूते वा लृङ् भविष्यति नित्यम्। अर्थात जातु यदोः लिङ् विधाने यदा यदि अनयोः अपि संख्यानं करणीयम्। यतो हि तत्र जातु यदोर्लिङ् इति सूत्रे यदा इति शब्दस्य प्रयोगविषये चिन्तनमस्ति। एतद् वार्तिकं कथयति यदा इत्यस्य यदि वा इत्यस्य अनयोः अपि उभयोरपि प्रयोगे क्रमशः तत्र
लिंग लकारस्य विधानं भवति यथा यदि भवद्विधा क्षत्रियं याजयेत् न श्रद्धे न वर्षयामि। एवं यदा भवद्विधा क्षत्रियं याजयेत् यदा भवद्विधा क्षत्रियं अत्र यदा इति शब्दस्य प्रयोगः। यदि भवद्विधा क्षत्रियं याजयेत् तो यदा भवद्विधा क्षत्रियं याजयेत् अत्र अनकृत्य विषये चिन्तनमस्ति। यदि भवद्विधा क्षत्रियं याजयेत् न श्रद्धते न मर्शयामि, अत्र च अमर्ष विषये तत्र प्रयोगः भवति। क्रियातुपत्तौ भूते वा लृङ्, क्रियातुपत्तौ सत्यां भूते भूतार्थे विकल्पेन लृङ् भवति, भविष्यत् काले नित्यं भवति इत्यर्थः। एवं रूपेण एतस्य व्याख्यानम् अत्र वर्तते। भाष्ये तावत् किं चिन्तनमस्ति तावत् वयं कथयामः। जातु यदोर विधाने यदा यद्योर उपसंख्यानम् तदेव वार्तिकम् अत्र भाष्येऽपि वर्तते। जातु यदा इत्यनयोः उपपदयोः सति यत् लिङ् विधानं भवति तत्र यदा इति पदेन यदा इत्यस्यापि ग्रहणं भवति, यदि इत्यस्यापि ग्रहणं भवति, उभय उपसंख्यानं करणीयम्। अत्र भाष्यकारस्यैव प्रयोगं काशिकाकारः स्वग्रन्थे उक्तवान्। अत्र भाष्यग्रन्थः वर्तते यदा भवद्भिदा क्षत्रियं याजयेत् यदि भवद्भिदा क्षत्रियं याजयेत्। एवमेव प्रयोगस्य विषयः वर्तते। इत्थम् एतत् सूत्रस्य व्याख्यानम् एतावत् एव वर्तते। अग्रे सूत्रं वर्तते यस्य व्याख्यानम् अत्र विहितमस्ति तत् सूत्रमस्ति शेषे लृड यदौ इति सूत्रमस्ति। एतत् सूत्रं कथयति, काशिग्रन्थे तस्य व्याख्यानं वर्तते यत् यच्च यत्राभ्याम् अन्यत्र चित्रीकरणं शेषः। अत्र शेष इति पदस्य किं तात्पर्यम्? शेष इति सूत्रात् पूर्वं यच्च यत्रयोः इति सूत्रं, गर्हायां च इति सूत्रं, चित्रीकरणे च इति सूत्रम् इति सूत्रत्रयं वर्तते। तत्र यच्च यत्र एतस्य प्रयोगः अस्ति। एवं चित्रीकरणम् इत्यस्यापि प्रयोगः वर्तते चित्रीकरणे। तो यत्र यच इति पदस्य यत्र इति पदस्य चित्रीकरणे इति पदस्य प्रयोगः तत्र एतत् सूत्र न प्रवर्तते। एतयोः भिन्न विषये अत्र शेषत्वेन यच्च यत्राभ्यां न चित्रीकरणे यच्च तत्र क्षमतां यच्च यत्राभ्याम् अन्यत्र यत्र चित्रीकरणं वर्तते शेषपदार्थः। तो शेषे उपपदे चित्रीकरणे गम्यमाने धातोः लृट् लकारः भवति, लृट् प्रत्ययः भवति यदि शब्दश्चेत् न प्रयुज्यते, यदि शब्दस्तत्र प्रयोगः न स्यात्। यतोहि लृट् यदौ इति लिखितं वर्तते। यथा अत्र प्रयोगः वर्तते अयं तत्र एतत् सूत्रं यद् वर्तते सर्वलकाराणाम् अपवादः। तत्र सर्वान् लकारान् प्रवाद्य अनेन तत्र लृट् लकारस्य विधानं भवति। अत्र आश्चर्यं चित्रम् अद्भुतम् अन्धो नाम पर्वतम् आरोक्ष्यति। अत्र नाम शब्दस्य प्रयोग आश्चर्यं चित्रम् अद्भुतम् अन्धो नाम पर्वतम् आरोक्ष्यति। बधिरो नाम व्याकरणम् अध्येष्यते। तत्र चित्रीकरणं वर्तते, किन्तु यच्च यत्र इत्याभ्याम् अन्यत्र वर्तते। एवं अयादाविति किम्? आश्चर्यं यदि सभुञ्जीत यदि सोधीत। अत्र यदा इति यदि इत्यस्य प्रयोगः वर्तते। फलतः अत्र एतत् सूत्रं न प्रयुक्त। अत्र तत्र लिङ् लकारस्य प्रयोगः भवति। लिङ् निमित्ताभावात् इह लृङ् न भवति। उच्यते अत्र यदि आश्चर्यं यदि समुञ्जीत यदि शोधीत। अत्र हेतु अत्र कथं नास्ति? अत्र हेतुस्त्वस्ति, आश्चर्यं वर्तते। लिङ् निमित्ताभावात् हि लिङ् निमित्तं नास्ति, अतः लृङ् लकारः न भवति इत्यर्थः। एवं
एतत्सूत्रस्य व्याख्यानम् अत्र वर्तते। भाष्यकारः एतत्सूत्रस्य व्याख्याने वदति चित्रीकरणे यदि प्रतिषेधानर्थक्यम् अर्थान्यत्वात्। चित्रीकरण विषये यदि इत्यस्य प्रतिषेधः अनर्थकः अस्ति। कथं प्रतिषेधः अनर्थकः? किं कारणम्? अर्थान्यत्वात्। न यदौ उपदे चित्रीकरणं गम्यते। अर्थात यदि प्रयोग विषये चित्रीकरणं न गम्यते, संभावना तत्र गम्यते। किं तर्हि संभावनम्? अतः अत्र चित्रीकरणे प्रतिषेधस्य आवश्यकता एव न। चित्रीकरणस्य अवधितो प्राप्तौ सत्यां प्रतिषेधः, अतः प्राप्तिरेव नास्ति। तर्हि कथं प्रतिषेधः इति विषयः चिन्तितः भगवता भाष्यकारेण। तेन चित्रीकरणे इत्यत्र यदि विषये प्रतिषेधः न वक्तुं शक्यते। किं कारणं? तत्र चित्रीकरणस्य अर्थस्य गम्यमानतैव नास्ति इति भाष्यकारेण प्रतिपादितम्। यतो हि चित्रीकरणम् आश्चर्यपदगम्यं वर्तते, न तु यदि पदेन गम्यं वर्तते, अतो अत्र न प्रवर्तते इत्यर्थः इति भगवता भाष्यकारस्य तात्पर्यमस्ति। अग्रे तत्र सूत्रं वर्तते हेतुमतोर्लिङ् इति सूत्रम्। एतस्य सूत्रस्य विषये तत्र काशिका ग्रन्थे प्रतिपादितमस्ति यत् अत्र हेतु इति पदस्य, हेतुमत इति पदस्य पूर्वं कः अर्थः इति निश्चेतव्यः। अत्र हेतु शब्दस्य अर्थः भवति हेतुः कारणम्। हेतुः कारणं भवति। तर्हि हेतुमत किमस्ति? फलम्, अर्थात कार्य कारण भावः। कार्यं फलं तदेव हेतुमत। हेतु तत्र कारणम्। तो हेतुभूते हेतुमति चार्थे वर्तमानात् धातोः। हेतुभूते हेतुमति चार्थे वर्तमानात् धातोः लिंग लकारस्य विधानं भवति। एतदपि सूत्रं सर्वलकाराणाम् अपवादः वर्तते। यत्र हेतु हेतुभावः भवति तत्र लिंग लकारस्य प्रयोगः भवति। दक्षिणेन चेत् यायात् न शक्तं पर्या भवेत्। यदि कमलकम् आह्वयेत् न शक्तं पर्या भवेत्। दक्षिण यानं तत्र दक्षिणे चेत् यायात् न शक्तं पर्या भवेत्। अत्र दक्षिणेन यानं हेतुः वर्तते, अपर्या भवनम् अत्र हेतुमत वर्तते। तो एवं अत्र हेतु भावः अत्र वर्तते। एवमेव यदि कमलम् आह्वयेत् अत्र न शक्तं पर्या भवेत्। अत्रापि तथैव कमलकस्य आह्वानम् अत्र हेतु वर्तते, शक्तस्य पर्या भवनम् अत्र हेतुमत वर्तते। अग्रे तत्र काशिकाकारः कथयति विभाषा चायमिषते भविष्यति च काले तेन लृडपि भवति दक्षिणेन चेद यास्यति न शक्तं पर्या भविष्यति। तत्र विभाषा ग्रहणं तावत् अनन्तरमेव अनुवर्तते। अत्र काशिकाकारः व्याख्याति यत् एतस्य सूत्रस्य प्रवृत्तिः विकल्पेन भवति। विभाषा चायमिषते भविष्यति काले च तेन भवति, तेन लृडपि भवति, लृटकार भवति। दक्षिणे चेद यास्यति न शक्तं पर्या भविष्यति। तत्र विभाषायाः ज्ञानं कथं स्यात् इत्यपि चिन्तनीयं भवति। उच्यते तत्र विभाषा ग्रहणं तावत् अनन्तरमेव अनुवर्तते। अर्थात् तत्र अनन्तरमेव तस्य सूत्रस्य अनुवर्तनं भवति। कस्मात् सूत्रात् तत्र भवति? विभाषा धातौ संभावन वचने अयद् इति सूत्रं वर्तते इतः पूर्वं। तस्मात् विभाषा इति सूत्र इत्यस्य अंशस्य अत्य अनुवृत्तिर्भवति स्वरितत्व प्रतिज्ञाबलात्। एवं रूपेण एतत् सूत्रस्य व्याख्यानं काशिका ग्रन्थे वर्तते। भाष्य ग्रन्थे तावत् एकं वार्तिकम् अस्ति हेतु हेतुमतोर्लिङ् वा। अर्थात् सूत्रस्य स्वरूपं भवतु हेतु हेतुमतोर्लिङ् वा इति ग्रहणं भवतु। हेतुमतोर्लिङ् वा इति वक्तव्यं
दक्षिणे चेद यायात न शक्तम पर्या भवेत् दक्षिणे चेद यास्यत् न शक्तम पर्या भविष्यति अनयोः प्रयोगयोः साधनाय हेतुहेतोर्लिङ् इति सूत्रे विभाषा ग्रहणं करणीयं हेतुहेतोर्लिङ् वा इति भवति। अग्रे तत्रुच्यते भविष्यदधिकारे च अतिरिक्तं वार्तिकं वर्तते। भविष्यत् अधिकारे च वक्त भविष्यत् अधिकारी भवति। यह मा भूत वर्षति इति धावति हन्ति इति पलायते। अत्र हेतुमद्भावोऽपि नास्ति भविष्यतर्थोऽपि नास्ति। वर्तमान विषये अत्र न भवति चेत् अत्र भविष्यत् इत्यस्य अधिकारं मन्यते। अग्रे तावत् उच्यते अथ इदानीं शतृशानचौ अत्र कस्मात् न भवता। हेतुः विषये अत्र शतृशानचौ प्रत्ययो कथं न भवता। एतेष्मिन् विषये भाष्यकारः कथयति देवत्रातो गलोग्राह इति योगे च सद्विधि मिथस्ते न विभाष्यन्ते गवाक्षाः संशितव्रताः। अर्थात अत्र एतस्य किं तात्पर्यं वर्तते। अत्र व्यवस्थिता विभाषा आश्रयणीया भवति। यथा देवत्राता व्यवस्थित विभाषाश्रयणात् तेन अत्र देवत्राता त्रात इति संज्ञायां भवति न तु देवत्राण इति। देवत्राण इति न भवति देवत्रात इति भवति। एवं गल शब्दः प्राण्यङ्गवाची भवति न तु गर शब्दः। विषय इति गर शब्दस्य प्रयोगः भवति न तु गल शब्दस्य। तेन ग्रीडकरणे धातोः अत्र अच् प्रत्यये सति रे तत्र निपातनात् रेफः भवति गल इति भवति। गलग्राह गलं गृह्णाति इति गलग्राह इति भवति। तो तस्यापि तत्र विकल्पेन रत्तरत्वभावः सिद्ध्यति। सर्वत्र गर इति न भवति गल इति न भवति अर्थभेदात्। एवं तत्र ग्राहः इति ग्रह इति ग्राह इत्यपि अर्थः भवति ग्रह इति भवति। तो ग्राह तत्र जलचर विषये ग्राह गृह्णाति इति ग्राहः और गृह्णाति इति ग्रह इति रूपद्वयं सिद्ध्यति। तत्र ज्योतिष विषये तत्र ग्रह इति वर्तते जलचर विषये ग्राह इति प्रयोगः भवति। अत्रापि तत्र अर्थ विशेषे अत्र विभाषा व्यवस्थिता वर्तते। एवं सद्विधि शतृशानस विधि तदापि तत्र सर्वत्र न भवति एवं रूपेण। एते मिथस्ते न विभाष्यन्ते अर्थात परस्पर तत्र एतेषां विभाषया प्रयोगः न भवति। गवाक्ष संशितव्रतः अत्र यथा गवाक्षः इत्यत्र अत्र विचारणीयं वर्तते। अत्र देवत्राणादिभिः एकस्मिन् विषये तत्र विकल्पः न भवति। एषा अत्र नुदविदोन् दत्रेति इति वा एवं अत्र नत्वम् अच विभाषा इति लत्वं विभाषाग्रह इति णव प्रत्ययः लक्षण हेतोः क्रियायाम् इति शतृशानच इत्यनयोः प्राप्ति नन्नोर्विभाषा इति विभाषानुवर्तनात् तद् विकल्पो भवति। गवाक्षः इत्यत्रापि यद्यपि अवङ् स्फोटायनस्य इति सूत्रेण वैकल्पिकी प्रवृत्ति अवङ् इत्यस्य भवति किन्तु गवाक्ष इति नित्यविधि सर्वेषां मते गवाक्ष इति सिद्ध्यति। अत्र स्मात् कारणात् अत्रापि एतस्मिन् विषये शतृशानच विषये तत्र या विभाषा सा व्यवस्थिता वर्तते अतः अत्र व्यवस्थितत्वात् अत्र न प्रवर्तते। एवं रूपेण एतस्य व्याख्यानम् अत्र एतस्य पद्यस्य वर्तते। अग्रे तावत् सूत्रमस्ति इच्छार्थेषु लिङ् लोटौ। इच्छार्थेषु लिङ् लोटौ इति सूत्रस्य अर्थः यः वर्तते तं वदति काशिकाकारः। इच्छार्थेषु धातुषु उपपदेषु धातोः लिङ् लोटौ एतौ प्रत्ययौ भवतः एतदपि सूत्रं सर्वलकाराणां स्वस्मिन् विषये अपवादः भवति।
इच्छा भुञ्जीत भवान् अत्र इच्छधातोः प्रयोगः वर्तते इच्छार्थक इच्छधातोः प्रयोगः अत्र तस्मिन् धातौ उपपदे सति अत्र धातुः विद्यमानः वर्तते भुज धातुः तो तस्मात् अत्र लिंग लकारे सति भुञ्जीत इति भवति इच्छामि भुङ्क्तां भवान् अत्र लोट लकारः भवति भवान् भुङ्क्तां भुङ्क्तां भुङ्क्ते तो एवं रूपेण एवं इच्छामि भुङ्क्तां भवान् कामये प्रार्थये एवं रूपेण तत्र भवति प्रयोगः काम प्रवेदन इति वक्तव्यम् इत्यपि एकं वार्तिकं वर्तते काम प्रवेदने भवति एतत् इयमाभूत् इच्छन् करोति अत्र न भवति इति काशिका ग्रन्थः भाष्यकारः एतस्मिन् विषये वदति इच्छार्थेषु लिंग लोटौ काम प्रवेदने चेत् काम प्रवेदने चेत् गम्यते इति वक्तव्यम् इह माभूत इच्छन् कटं करोति इच्छार्थेषु एव रूपेण एतस्य व्याख्यानं वर्तते अर्थात् काम प्रवेदनं यत्र गम्यते तथैव भवति अन्यत्र न भवति अग्रे प्रसिद्धं सूत्रमस्ति भाष्य ग्रन्थे विधि निमन्त्रणा मन्त्रणाधीष्ट संप्रश्न प्रार्थनेषु लिङ् पूर्वं काशिकादृशा एतस्य विषये किञ्चित् उच्यते काशिकाकारः एतत् सूत्रं व्याचक्षाणः वदति विधि प्रेरणं निमन्त्रणं नियोगकरणम् आमन्त्रणं कामचारकरणम् अधीष्टं सत्कारपूर्वकः व्यापारः संप्रश्नः संप्रधारणं प्रार्थनं याचना विद्याद्यर्थेषु धातोर् लिङ् प्रत्ययः भवति एतदपि सूत्रं सर्वलकाराणाम् अपवादः विद्यादयश्च प्रत्ययार्थ विशेषणं वर्तते एतेषु अर्थेषु विद्यमानेषु अत्र लिङ् लकारस्य विधानं भवति विद्यादि विशिष्टेषु कर्त्रादिषु लिङ् प्रत्ययः भवति विद्यादि विशिष्टेषु कर्त्रादिषु अत्र धातोः लिङ् लकारस्य प्रयोगः भवति विधौ तावत् कटं कुर्यात् ग्रामं भवान् आगच्छेत् निमन्त्रणे इह भवान् भुञ्जीत् इह भवान् आसीत् आमन्त्रणे इह भवान् आसीत् इह भवान् भुञ्जीत् अधिष्ठे तत्र अधिच्छामो भवन्तं माणवकं भवान् उपनयेत् संप्रश्ने किं नु खलु भो व्याकरणम् अधीय प्रार्थने भवति मे प्रार्थना व्याकरणम् अधीय एवं रूपेण अत्र प्रयोगाः विद्यादेः अत्र दर्शिताः वर्तन्ते पश्यामस्तावत् भाष्ये तस्य सूत्रस्य विचारः कीदृशः वर्तते भाष्यकारः कथयति तत्र पूर्वमेव कश्चन भाष्यकारस्य प्रश्नः भवति विध्यधीष्टयोः को विशेषः विधि इत्यत्र प्रेरणा भवति अधिष्ठ इत्य विषये प्रेरणा भवति अतः उभयोः अत्र भेदः कः वर्तते यतोहि उभयोः अपि नियोगरूपत्वम् एव अस्ति नियोगः नाम प्रवर्तकनिष्ठः प्रवृत्त्यनुकूलः व्यापारः एवं एतस्य विषये कैयटेन प्रतिपादितं विधिर्नाम प्रेषणम् उभयोः तत्र अर्थं वदति भाष्यकारः कथयति उभयोः नियोगस्य सम्बन्धे सत्यपि अत्र उभयोः अर्थभेदः विधिः केवलं प्रेषणं भवति किन्तु अधिष्ठं केवलं प्रेषणं प्रयोजकं न भवति अपि तु सत्कारपूर्विका व्यापारणा भवति सत्कारपूर्वकः व्यापारः भवति एवमेव अग्रे तत्र प्रश्नः वर्तते अथ निमन्त्रणा मन्त्रणयोः को विशेषः अत्र एकं विवेचनीयमस्ति एतस्मिन् विषये कैयटग्रन्थः नागेशग्रन्थश्च अवलोकनीयः वर्तते
प्रेषणम् इत्यस्य भृत्यादेः कस्याश्चित् क्रियायां नियोजनम्। भृत्यादेः कस्याश्चित् कस्याञ्चित् क्रियायां नियोजनम् इति प्रेषण इत्यस्य विधि इत्यस्य अर्थं वदति कैयटः। अधिष्टं नामेति गुरुवादेस्तु पूज्यस्य व्याकरणम् अधीष्टं प्रपंचार्थम न्याय व्युत्पादनार्थम वा अर्थभेदम आश्रित भेदेन उपादानम विधि निमंत्रणादीनां कृतं वर्तते। विधि रूपता ही सर्वत्र अन्वयिनी विद्यते एवं रूपेण कैयटः व्याख्याति। अत्रैव सूत्रे प्रतिपादयति भाष्यकारः, भाष्यग्रन्थः यः वर्तते तस्य प्रतिपादनम् अत्र करोति नागेशः। एतेन नियोगः इष्टसाधनता ज्ञानम् इति परास्तम्। कस्य तत्र प्रवर्तना नियोगः इष्टसाधनता प्रकारकं ज्ञानमेव वर्तते, तत् केवलं नास्ति, केवलं ज्ञानं नास्ति, तस्य विषये विधिः अपि वर्तते। अतः एतत् तथा शोभनीयं तत्र तथा नास्ति। ये तत्र बोद्धारः सन्ति तस्य विषये तत्र तथा सम्यक्तया ज्ञानं कुर्वन्ति। अधिष्ठानां गुरुवादिषु पूज्यस्य व्यापारस्य अधिष्ठम् इत्यर्थः। प्रपंचार्थं न्यायव्युत्पादनार्थं वा अर्थभेदम् आश्रित्य भेदेन उपादानं विद्यादीनाम् अत्र कृतं वर्तते। विधिरूपता ही सर्वत्र अन्वयिनी वर्तते, सर्वत्र विधेः विरूपणायाः सत्त्वात्। एवं कैयटः तत्र कैयटः व्याख्याति। नागेशभट्टस्तावत् अत्र हेतुमिति सूत्रस्थ लिंग णिचोः पर्यायत्व शंका परभाष्य विरोधापत्तेः इत्याहु इति उक्तवान्। अत्र न्यायेति इति प्रतीकमादाय तत्र कथयति शब्द शक्ति विषय। न्याय इत्यर्थः शब्द शक्ति विषय इत्यर्थः। तस्य भावमपि प्रकटयति। अयं भावः निमन्त्रणादि शब्दानां प्रयोजकनिष्ठ व्यापार वाचकत्वस्य सर्वसम्मततया विधि शब्दस्यापि प्रयोजक बोधनिष्ठ व्यापारवादित्वं न व्यापारवाचित्वं न इष्ट साधनत्व प्रकारक क्षम्यतां पुनः कथयामि। इष्ट साधन इष्ट तत्र इष्ट साधनत्वादि बोधकत्वं निमंत्रणाय शब्दानां प्रयोजक व्यापार सर्वसम्मतया विधि शब्दस्या प्रयोजक निष्ठ व्यापार वाचित्वं न वर्तते, न तो इष्ट साधनत्वादि बोधकत्वम् अस्ति। सच अत्र प्रयुज्यमान लिंगादि रूपः एव वर्तते इष्ट साधन रूपः। सच प्रेरणात्वेन लिंग शक्यः प्रेरणत्वं च अखंडोपाधि भवति। तत्र खंडनं नास्ति। एकस्य रूपभेदेन वाच्यवाचकत्वे उपपद्येते। सच लोके पुनः सच लोके पुरुषनिष्ठः एवं तत्र एकस्यैव रूपभेदेन वाच्यवाचकत्व उपपद्येते। एकस्यैव तत्र रूपभेदेन वाच्यवाचकत्वं तत्र निष्पद्यते। एवं रूपेण अत्र व्याख्यातवान्। यथा सच लोके पुरुषनिष्ठः वेदे ईश्वरनिष्ठः वेदस्य अकर्तृकत्वादिनां मते शब्दनिष्ठा भवति। शब्दरूपत्वाच्च सा शाब्दी भावना इत्युच्यते इति मंजूषायाम् एतस्य विषये नागेशभट्टः कथयति। अहं प्रतिपादितवान् इति। अथ निमन्त्रणमन्त्रः को विशेषः इति विषये यः प्रश्नः भाष्यकारस्य तस्मिन् विषये भाष्यकारः समादधाति। सन्निहितेन निमन्त्रणं भवति, असन्निहितेन आमन्त्रणम्। अर्थात् यः समक्षमे वर्तते तस्य कृते यत् निवेदनं प्रेरणं तत् निमन्त्रणं भवति। यः अत्र उपस्थितः नास्ति
अन्यत्र वर्तते तद् विषये तत्र आमन्त्रणं भवति। अत्र अस्सिन् तत्र एतस्य विषये भाष्यकारः कथयति एतत् समाधानं नोचितं नैषोऽस्ति विशेषः। असन्निहितेनापि निमन्त्रणं भवति सन्निहितेन चामन्त्रणं। यः समीपवर्ती वर्तते तस्य कृतेपि आमन्त्रण शब्दस्य प्रयोगः भवति, यः दूरे भवति तस्य कृतेपि निमन्त्रण इति शब्दस्य प्रयोगः भवति। कथं भवान् वदति यः सन्निहितः तस्य कृते निमन्त्रणं भवति, यश्च असन्निहितः तस्य कृते आमन्त्रणं भवति इति भवता कथनं तत्र शोभनं न प्रतिभाति। अत्र सिद्धान्ततया भाष्यकारः कथयति एवं तर्हि यन्नियोगतः कर्तव्यं तन्निमन्त्रणं। नियोगतः अवश्य कर्तव्यतया नैमित्तिकं यत् कार्यं तत् निमन्त्रणं भवति। निमन्त्रण विषयत्वात् तदेव निमन्त्रणं। किं पुनस्तत् हव्यं कव्यं च। हव्यकार्यं यदा भवति कव्यकार्यं भवति। हव्यं नाम तत्र देवयजनादिकार्यं, कव्यं नाम पितृयजनकार्यं। ब्राह्मणेन सिद्धं भुज्यताम्, ब्राह्मणः सिद्धानं तत्र भुज्यताम् इत्युक्ते अधर्मः प्रत्याख्यातुः। तस्य यः प्रत्याख्यानं तस्य कृते अधर्मः भवति। आमन्त्रणे कामचारः, आमन्त्रणे कामचारः नाम स्वेच्छा तत्र करोति। काम्यकर्मणि कामनया प्रवृत्तिः इति कामचार इति शब्दस्य तात्पर्यं भवति। इत्थम् एतस्मिन् विषये कैयटेन उक्तम्। अनेन तत्र एतद्विचनं सिद्ध्यते। अग्रे पुनः आक्षेपः भवति कथं पुनः इदं विज्ञायते निमन्त्रणादीनाम् अर्थः। यः अर्थः निमन्त्रणादीनां भवता कथितः तर्हि तस्य हेतुः का तस्य तथा अर्थस्य का। एतत् निमन्त्रणादीनां यः अर्थः वर्तते कथम् अत्र विज्ञायते, कथं ज्ञायते। आहोस्विन् निमन्त्रणादिषु गम्यमानेषु इति अर्थः स्यात्। निमन्त्रणादिषु अर्थेषु गम्यमानेषु धातोः लिङ्गकारः भवति। कश्चात्र विशेषः अर्थात् कः अर्थः तत् स्वीकरणीयः। किमिह विध्यादयः प्रत्ययस्य अभिधेयत्वेन निर्दिष्टाः अथवा विशेष विधेय भावेन निर्दिष्ट विषय भावेन निर्दिष्टाः। कः अत्र हेतुः वर्तते। भाष्यकारः यः अत्र प्रश्नः उत्थापितः तस्मिन् विषये कात्यायनः वदति निमन्त्रणादीनाम् अर्थे चेत् आमन्त्र्यै निमन्त्र्यै भवन्तम् इति प्रत्ययानुपपत्तिः प्रकृत्यभिहितत्वात्। अर्थात् निमन्त्रणादीनाम् अर्थे चेत् अत्र लिङ्गकारस्य विधानं भवति। तर्हि आमन्त्र्यै निमन्त्र्यै भवन्तम् इत्यादि प्रत्यानुपत्ति स्यात्। एवं रूपेण तत्र लोट्लकारस्य आपत्ति स्यात्। यतो प्रकृत्यभिहितत्वात् सः अर्थः प्रकृत्या अभिहितः कथितः वर्तते। निमन्त्रणेदानाम् अर्थे चेद् आमन्त्र्यै निमन्त्र्यै भवन्तम् इति प्रत्ययो न उपपद्यते। इति प्रत्ययस्य तत्र सिद्धिर्न स्यात्। किं कारणं प्रकृत्यभिहितत्वात्। अर्थात् प्रकृत्यैव सः अर्थविहितः तस्य बोधनाय पुनः प्रत्ययस्य विधानस्य आवश्यकता न भवति। प्रकृत्या विहितः स अर्थः इति कृत्वा प्रत्ययो न प्राप्नोति। प्रकृत्यभिहितत्वात् इत्यस्य किं तात्पर्यं। प्रकृत्याः यः अर्थः न अभिधीयते तत्रैव प्रत्ययेन भाव्यं न तु प्रकृत्यभिहिते अर्थे। प्रकृत्या यः अर्थः तत्र अभिहितः न भवति, कथितः न भवति, तत्रैव प्रत्ययेन तत्रैव इत्यस्य तात्पर्यं भवति तस्मिन् स्थले एव प्रत्ययेन भाव्यं तस्य प्रत्ययस्य विधानं भवति न तु प्रकृत्यभिहिते अर्थे। प्रकृत्यभिहिते अर्थे तस्य न भवति। तदम् उक्तार्थानाम् प्रयोगः इति नियमात् तत्र प्रत्ययविधानमेव न स्यात्। विषयपक्षाश्रये तु प्रकृत्यभिहितेषु विद्यादिषु तत्सत्रामाश्रयः प्रत्ययः सिद्ध्यति।
यदा तद विषये इत्युच्यते, विषय पक्षाश्रये तु प्रकृत्या तस्य अर्थस्य तस्मिन् तेषु अर्थेषु अभिहितेषु अपि विद्यादिषु तत्सत्ता मात्राश्रयः प्रत्ययः तत्र सिद्ध्यति इत्थं कैयटः एतस्य विषये कथितवान्। अग्रे तत्र पुनः भाष्यग्रन्थः वर्तते, वार्तिकग्रन्थश्च। वार्तिककारः कथयति द्विवचन बहुवचन प्रसिद्धिश्चेत् एकार्थत्वात्। द्विवचन बहुवचनयोः च अप्रसिद्धिः किं कारणम्? एकार्थत्वात्, एकस्यैव अर्थस्य कथनात्। एकोऽयम् अर्थः निमन्त्रणं नाम तस्य एकत्वात् एकवचनमेव प्राप्नोति इति अत्र प्रतिपादितम्। एवमेव अग्रेपि तत्र भाष्यकारः कथयति अस्तु तर्हि निमन्त्रणादिषु गम्यमानेषु इत्येव अर्थः स्यात्। उच्यते इह प्राप्नो देवदत्तः भवन्तम् आमन्त्रयते, देवदत्तः भवन्तम् निमन्त्रयते, अत्रापि आमन्त्रयै निमन्त्रयै इति स्यात्। लोट् लकारस्य विधाने कृते सति अत्र एतस्मिन् विषये अत्र भाष्यकारः पुनः प्रतिपादयति यत् सिद्धं तु द्वितीयाकांक्षस्य प्रकृते प्रत्ययार्थे प्रत्यय विधानात् सिद्धमेतत् कथं? द्वितीयाकांक्षस्य धातोः प्रकृत्यर्थे प्रत्ययो भवति इति तत्र एवं रूपेण अपि चिन्तनं भवितुमर्हति। द्वितीयाकांक्षस्य धातोः प्रकृते प्रत्ययार्थे प्रत्ययो भवति इति वक्तव्यम्। के पुनः प्रकृताः अर्थाः? भावकर्मकर्तारः, भावकर्मकर्तारः इति अर्थाः तत्र भवन्ति। तेषु अर्थेषु अत्र एतत् सूत्रं प्रवर्तते इत्यर्थः। उच्यते एवमपि सिद्धं प्राप्नोतु भवान् आमन्त्रणम्, अनुभवतु भवान् आमन्त्रणम् इत्यपि तत्र प्रयोगः स्यात्। प्राप्नोतु भवान् आमन्त्रणम्, अनुभवतु भवान् आमन्त्रणम् इति यत्र द्वितीयः आकांक्षते तत्र एव स्यात्। इदं तु न सिद्ध्यति निमन्त्रयै आमन्त्रयै, एतत् सिद्धिर्न भवितुमर्हति। अत्र विषये भाष्यकारः प्रतिपादयति यत् अत्रापि द्वितीयः आकांक्षते। कः? निमन्त्रिः एव, निमन्त्रिः एव यस्य निमन्त्रणं के निमन्त्रयै निमन्त्रणम्, आमन्त्रयै आमन्त्रणम्। एवम् अत्र चिन्तनं वर्तते भाष्यकारस्य। भाष्यकारः कथयति अग्रे यत् कथं पुनर्निमन्त्रिः नाम निमन्त्रणम् आकांक्षेत। निमन्त्रिः कथं निमन्त्रणम् आकांक्षेत इति प्रश्नः भवति। समाधानः भवति दृष्टश्च भावेन भावयोगः, भावेन भावयोगः अत्र दृष्टः वर्तते। तद् यथा इषिः इषिणा युज्यते, स्त्रीत्वं च स्त्रीत्वेन, इषिः इच्छा, इषिणा इच्छया युज्यते, स्त्रीत्वं च तत्र स्त्रीत्वेन वर्तते। एवं यावता च अत्रापि द्वितीयः आकांक्षते, अत्रापि तथा एव दत्तः वर्तते। द्वितीयः कः भवति अत्र? एवं अग्रे तत्र चिन्तनं भवति। अस्तु तर्हि निमन्त्रणादीनाम् अर्थः, निमन्त्रणादीनाम् अर्थः अर्थे इति भवति। ननु चोक्तं निमन्त्रणादीनाम् अर्थे चेत् आमन्त्रये निमन्त्रये भवन्तम् इति प्रत्यानुपत्तिः प्रकृत्यभिहितत्वात् इति स्यात् इति दोषः तत्र दत्तः। भाष्यकारः एषः दोषः नास्ति, नैष दोषः। योऽसौ द्वितीयः आकांक्षते स एव मम प्रत्यार्थो भविष्यति। योऽसौ द्वितीयः आकांक्षते निमन्त्रयै भवन्तम् इति अवश्य कर्तव्यं भवता भोजनादिषु मया निमन्त्रणम्
इति निमंत्रण से आवश्यक कर्तव्यता लक्षणम अत्र निमंत्रण वर्तते तर्हि प्रकृति प्रत्यार्थयोः भेदः अत्र सिद्ध्यति। अतएव ननु चोक्तं निमंत्रणादीनाम् अर्थे चेदामन्त्रये निमन्त्रै भवन्तम् इति प्रत्यानुपत्तिः तत् स्थितिर्नास्ति, तस्य संशोधनं कृतवान्। एवम् अग्रे तावत् किमस्ति अत्र उच्यते नैष दोषः योऽसौ द्वितीयः आकांक्षते स एव मम प्रत्यार्थो भविष्यति यदस्तसो मम प्रत्यार्थः भवति। अयं तर्हि दोषः द्विवचन बहुवचन प्रसिद्धिरेकार्थत्वात् इति। द्विवचन बहुवचन वचनस्य अप्रसिद्धिः भवति उभयोः एकदेशत्वात्। एवं कर्तुं शक्यते। अग्रे तावत् एषोऽप्यदोषः उच्यते अत्रापि दोषः नास्ति। सुपां कर्मादयोऽप्यर्थः संख्या चैव तथा तिङाम्। यदि भाष्यकारः प्रकटे सुपां संख्या चैव अर्थः कर्मादयश्च। सुपां अर्थात् सुप् तिप् इत्यादि सुप् सु औजस् इत्यादीनां कर्मादयः अपि अर्थाः वर्तन्ते। संख्या चैव तथा तिङाम्, संख्यापि वर्तते। तो तिङाम् अर्थः तत्र कर्मादयः अपि भवन्ति संख्यापि भवति। सुपां संख्या चैवार्थः कर्मादयश्च तथा सुपां सुप्रत्ययानां कर्मादयः अपि अर्थाः भवन्ति संख्या चैव, संख्या अपि तथैव ग्रहणं क्रियते। सुपां संख्या चैवार्थः कर्मधारयः, सुपां संख्या चैवार्थः कर्मधारयः। एवं अग्रे तत्र प्रतिपादनं वर्तते सुपां संख्या कर्मादयश्च प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु वा इति श्लोकवार्तिकं वर्तते। सुपां कर्मादयो प्रथा संख्या च तथा तिङां प्रसिद्धो नियमस्तत्र नियमः प्रकृतेषु। अत्र विषये वार्तिककारः प्रसिद्धः नियमः तत्र प्रसिद्धः तत्र नियमः। कः नियमः तत्र प्रसिद्धः वर्तते? नियमः प्रकृतेषु वा अथवा प्रकृतान् अर्थान् अपेक्ष नियमः भवति। प्रश्नः भवति केच प्रकृताः अर्थाः वर्तन्ते? उच्यते एकत्वादयः। यतो एकत्वविवक्षायां तिप् भवति, द्वित्वविवक्षायां तस् भवति, बहुत्वविवक्षायां जस् भवति, नारायण तिप् तस् झि इति भवति। एवं अथवा प्रकृतान् तत्र प्रकृतान् अर्थान् अपेक्ष नियमः भवति। केच प्रकृताः एकत्वादयः, एकत्वविवक्षा, द्वित्वविवक्षा, बहुत्वविवक्षा। एकस्मिन् एकवचनं तत्र एकस्मिन् एकवचनमेव भवति तत्र। एवं तत्र द्वित्वविवक्षाम् एकवचनं, बहुत्वविवक्षाम् एकवचनं न भवति। एवं द्वित्वविवक्षायां द्विवचनमेव भवति, एकवचनं बहुवचनं न भवति। एवं बहुत्वविवक्षायां बहुवचनमेव भवति, एकवचनं द्विवचनं न भवति। अयं नियमः भवति प्रकृते अपि। अतएव भाष्यकार अथवा प्रकृतान् अर्थान् अपेक्ष नियमः भवति। केच प्रकृताः एकत्वादयः एकस्मिन्नेव एकवचनं न द्वयोः बहुषु, द्वयोरेव द्विवचनं न एकस्मिन् बहुषु, बहुष्वेव बहुवचनं न एकस्मिन् न द्वयोः इति एवं रूपेण वेदनिमन्त्रण इति सूत्रं सम्यक्तया भगवता भाष्यकारेण प्रतिपादितं काशिकग्रन्थेऽपि तथैव तस्य अतीव शोभनतया विचारः वर्तते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारत।